प्यारे भक्तों, आज रविवार का दिन सूर्यदेव को समर्पित है। यदि आज यह वीडियो आपको मिला है तो समझ लीजिए अब आपके बुरे दिन समाप्त होने वाले हैं। आज हम आपको जो मंत्र सुनाने वाले हैं वह संसार का सबसे चमत्कारी मंत्र है। भगवान सूर्यदेव को जल अर्पित करते समय इस मंत्र का प्रतिदिन आपको मात्र 11 बार जाप करना है। जब आप हर रोज 11 बार इस मंत्र का जाप करेंगे तो आपकी हर मनोकामना पूरी हो जाएगी। यह मंत्र इतना शक्तिशाली है कि इस समय यदि आप गरीबी का सामना कर रहे हैं तो कुछ समय बाद आपकी गरीबी दूर हो जाएगी। परिवार में सदा सुख शांति बनी रहेगी, घर में कोई कलेश नहीं होंगे। जीवन में जिस भी चीज़ से परेशान हैं उस परेशानी का समाधान आपको मिल जाएगा। लेकिन एक बात का ध्यान रखना, यदि मंत्र को किसी कारण से जाप नहीं कर सकते तो इस मंत्र को अपने मोबाइल में प्रतिदिन लगाकर सुने। इस मंत्र को सुनने मात्र से भी आपको वह सभी लाभ मिलेंगे जो मंत्र को जाप करने से मिलते हैं। तो चलिए भगवान की कृपा से इस मंत्र की शुरुआत करते हैं। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ। सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ एहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः।